गोकुलनन्दनकल्पवल्लीम् श्रीरङ्गराजहरिचन्दनयोगदृश्याम् साक्षात् क्षमां करुणया कमलामिवान्याम् गोदाम् अनन्यशरणः शरणं प्रपद्ये वैदेशिकश्रुतिगिरामपि भूयसीनाम् वर्णेषु मातिमहिमानहिमादृशां ते इत्थं विदन्तमपि मां सहसैव गोदे मौनद्रो मुखरयन्ति गुणास्त्वदीयाः त्वत्प्रेयसश्रवणयोरमृतायमानाम् तुल्यां त्वदीयमणिनूपुरसिञ्चितानाम् गोदे त्वमेव जननि त्वदभीष्टभारहाम् वाचं प्रसन्नमधुरां मम संविधेहि कृष्णान्वयेन दधतीं यमुनानुभावम् तीर्थैर्यथावदवगाह्य सरस्वतीं ते गोदे कस्मरतियां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमुचः कवीनाम् अस्मादृशाम् अपकृतौ चिरदीक्षितानाम् अह्नायते विदयते यदसौ मुकुन्दः तन्निश्चितं नियमितस्तव मौलिदाम्ना तन्त्रीनिनादमधुरैश्च गिरां निकुम्भैः शोणाधरेऽपि कुचयोरपि तुङ्गभद्रा वाचां प्रवाहनिवहेति सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजात्स्वभावात् गोदापि देवि कवितुर्ननु नर्मदाति वल्मीकश्रवणतो वसुधात्मनस्ते जातो बभूव समुनिः कविसार्वभौमः गोदे किमद्भुतमिदं यदपि स्वदन्ते वक्त्रारविन्दकरन्दनिभाः प्रबन्धाः भोक्तुं तव प्रियतमं भवतीव गोदे भक्तिं निजां प्रणयभावनया गृह्णन्तः उच्चावचैर्विरहसङ्गमजैरुदन्तैः शृङ्गारयन्ति हृदयं गुरवत्वतीयाः मातस्तमुत्थितवतीम् अधिविष्णुचित्तम् विश्वोपजीयममृतं वचसा दुहानाम् तापच्छिदं दिनरुचेरिव मूर्तिमन्याम् सन्तप्पयोधि दुहितुस्तहजां विदुस्त्वाम् तातस्तु ते मधुविदस्तु तिलेशवश्यात् कर्णामृतैस्तुतिशतैरनवाप्तपूर्वम् त्वन्मौलिगन्धसुभगाम् उपहृत्यमानाम् लेभेर्महत्तरपदानुगुणं प्रसादम् दिक्दक्षिणापि परिपक्तिमपुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् यत्रैव रङ्गपतिना बहुमानपूर्वम् निद्राणुनापि नियतं निहिताः कटाक्षाः प्रायेण देवि भवती जपदेशयोगात् गोदावती जगति संयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः